ओम श्री बटुक भैरवाय नमः। बटुक भैरव सहस्रनाम स्तोत्र विनियोग। अस्य भैरव सहस्रनाम स्तोत्रस्य ब्रह्मानंद भैरव ऋषिः त्रिष्टुप छन्दः। बटुक भैरव देवतः बम बीजम ह्रीं शक्तिः सर्वाभीष्टार्थ जपे विनियोगः। करन्यास। ओम ह्रां बाम अंगुष्ठाभ्याम नमः। ओम ह्रीं बीं तर्जनीभ्यां नमः। ओम ह्रूं ब्रूं मध्यमाभ्यां नमः। ओम ह्रैं ब्रैं अनामिकाभ्यां नमः। ओम ह्रौं बौं कनिष्ठिकाभ्यां नमः। ओम ह्रः बः करतलकर पृष्ठाभ्यां नमः। अंगन्यास। ओम ह्रां बां हृदयाय नमः। ओम ह्रीं बीं शिरसे स्वाहा। ओम ह्रूं ब्रूं शिखाय वषट्। ओम ह्रैं बैं कवचाय हुम्। ओम ह्रौं बौं नेत्रत्रयाय वोषट्। ओम ह्रः बः हस्तराय फट्। ध्यान मंत्र। उद्यद्भास्करं सन्निभं त्रिनयनं रक्तांगराणस्त्रजं स्मेरायं वरदं कपालं मन्त्रं शूलं दधानं करः नीलग्रीवमुदारं कौस्तुम्भधरं शिताशु चूडोज्ज्वलं वधूकारणवारुसं भयहरं देवं सदा भावयेत्। अथ सहस्रनाम। ओम ह्रीं बटुकः कामदो नाथो अनाथ प्रिय प्रभाकरः भैरवी भीतिः दर्पः कन्दर्पो मीनकेतनः हडो बटुक भूतेशो भूतनाथः प्रजापतिः दयाल क्रूर ईशानो जनिषो लोकवल्लभः देवो दैत्येश्वरो वीरो वीरबन्धो दिवाकर बलिप्रियः सुरश्रेष्ठः कनिष्ठो नैष्टिकः शिशुः महाबली महातेजा वित्तजो द्युतिवर्धनः तेजस्वी वीर्यवान वृद्धे विवृद्धे भूतनायकः बालकः पालकः कामो विकामः काममर्दनः कालिका रमणः कालीनायकः कालिकाप्रिय कालीशः कालीशकान्तः कालिकानन्दवर्धनः कालिका हृदयज्ञानी कालीकान्त नमो नमः। खगेशः खेचरः खेटो विशिष्टो खेटकप्रियः कुमारः क्रोधिनः कालीप्रियः पर्वतरक्षकः गणेज्यो गणयो गूढो गूढप्रायो गणेश्वरः गणनाथो गणश्रेष्ठो गणमुख्या गणप्रियः घोरनादो घनश्यामो घनस्वामी घनान्तकः चम्पकाभीश्चिरञ्जीवो चारुवेशश्चराचरः चिन्त्योऽचिन्त्य गुणोऽधिमानसु चित्तस्थश्चित्तीश्वरः छत्री छत्रपतिश्छत्ता छिन्न नासा मनः प्रियः छिन्नभश्चिन्न संतायश्चीच्छद्दरीनान्तक जेता सिस्नूरजहिशानो जनानदो जनेश्वरः जनको जनसन्तोषो जयजाप विनाशनः सासधरो जनाराध्यो जनाध्यक्षो जनप्रियः जीवः जीवदो जन्तुर्जीवनाथो जलेश्वरः जयदो पित्वरो जिह्यो जय श्री जयवर्धनः जय भूमिर्जयकारी जय हेतुरजयेश्वरः अंकारकृत नन्तात्मा झंकार हेतुरात्मभुः झंझोश्चरी हरिभर्ता बिभर्ता भृत्यकेश्वरः शीतकार हृदयात्मा टंके शोठंक नायकः ठकार भूठर धृशो गिरिपृष्ठकरः पतिः ढुंडिर्ढक् वकाप्रियः पान्थो ढुंडिराजो निरन्तकः ताम्रस्तीमरश्वस्तोता तीर्थराजस्तडित्प्रभः त्रियक्षस्त्रयक्षकस्तम्भः स्ताक्षकस्तम्भटेश्वरः स्थालस्यः स्थावरस्ताता स्थिरबुद्धिः स्थिरेन्द्रियः स्थिरज्ञानी स्थिरप्रीतिः स्थिरस्थितिः स्थिराशवः दामो दामोदरी दम्भो दडिमी कुसुमप्रियः दारिद्र्यः दमी दिव्यो दिव्यदेहो दिनप्रभः दिनकरो दिवानाथो दिवशेषो दिवाकरः दीर्घश्रवरोदल ज्योतिर्दलेशी दलसुन्दरः दलप्रियो दलाभासो दलपूज्यो दलप्रभुः दलकान्तिर्दलाकारो दलसेको दलार्चितः दीर्घबाहु दलश्रेष्ठो दललुब्धो दलाकृतिः दानवश्यो दयासिन्धुर्दयालुदर्शी वल्लभः धनेशो धनदो धर्मो धनराजो धनप्रभुः धनप्रदो धनाध्यक्षो धनमान्यो धनञ्जयः धीधरो धातुको धाता ध्रुवो धूमलवर्धनः धनिष्ठा ध्रुवलच्छवी धनकाम्यो धनेश्वरः धीरो धरतरो धेनुधीर्रशो धरणी प्रभु धराधीशो धरानाथो धरणी नायको धरः धराकान्तो धरापालो धरणी जनवल्लभः
धराधरो धरो धृष्टो धृतराष्ट्रो धनीश्वरः नारदो नीरदो नेता नीतिपूज्यो नीतिप्रियः नीतिलभ्योन्नतिशम्नि नीतिलब्धो व्रतीश्वरः पार्थिवः पार्थ सम्पूज्य पार्थदा प्रणतः प्रथुः पृथिवीशः प्रथासूनः पृथिवीभत्य ईश्वरः पुराणः पार्धः पार्थः पांचली पावकः प्रभु पूर्वः पूर्वः सुरपति श्रेयान् प्रीतिदः प्रीतिवर्धनः पार्वतीशः परेशानः पार्वती हृदयप्रियः पार्वतीरमणः पूतः पवित्रः पापनाशनः पात्रिपत्रालि सन्तुष्टः परितुष्टः पुमान् प्रियः परवेशः पर्वताधीशः पर्वतो नायकात्मजः फागुनस्तु फणनाथः फणीशः फणरक्षकः फणीयतिः फणीशानः फणराजः फणाकृतिः बलभद्रो बलीबालो बलधीर बलवर्धनः बलप्राणो बलाधीशो बलिदान प्रियङ्करः बलिराणे बलिप्राणे बलिनाथो बलप्रियः बलोवरश्च बालेशो बालकः प्रियदर्शनः भद्रो भद्रपदो भीमो भीमसेनो भयङ्करः भवानीशो भवेशानो भवानी नायको भगः नकारो माधवो मीनो मीनकेतुर्महेश्वरः महेशु मर्दनो मन्थो मिथुनेशो अमराधिपः मरीचिर्मञ्जुलो मोहो मोहा मोहमर्दनः मोहको मोहनो मेधाप्रियो मोहो विनायकः महीपतिर्महिषानो महीराजो मनोहरः महीश्वरो महीपालो महीनाथो महीप्रियः महीधरो महादेवो मनुराजो मनुप्रियः मौनी मौनधरो मेधो मन्दारो मतिवर्धनः मतिदो मंथरो मंत्रो मंत्रीशो मंत्रनायकः मेधावी मानदो मानो मानः मानमर्दनः मीनुको मकराधीशो मधुरो मणिरञ्जितः मणिरभ्यो मणिभ्राता मणिमण्डनमण्डितः मन्त्र्यो मन्त्रदो मुग्धो मोक्षदो मोक्षवल्लभः मल्लो मल्लप्रियो मञ्चो मल्लको मेलन् प्रभुः मल्लिको मल्लिकागन्धी मल्लिका कुसुमप्रियः मालतीशो मघानाथो मोघमूर्तिरधेश्वरः मूलाभो मूलहा मूलो मूलदो मूलमत्सरः माणिक्यरोचिः सम्मुग्धे मणिकूटो मणिप्रियः मुकुन्दो मदनो मन्दो मन्दवन्ध्यो मनुप्रभुः मनस्थो मेनकाधीशो मेनकाप्रियदर्शनः यामो यामो यमी देवो यादवो यदुनायकः याज्ञकी याज्ञक्यो यज्ञो यज्ञेशो यज्ञवर्धनः रमापति रमाधीशे रमेशो रमावल्लभः रमापति रमानाथो रमाकान्तो रमेश्वरः रेवती रमणो रामो रामेशो रामनन्दनः रमामूर्तिरतीशानो राकाय नायको रवि लक्ष्मीधरो ललजिह्व्यो लक्ष्मीबीजजपेरतः लम्पटो लम्बराजेशो लम्बोदरो लकारभुः वामनो वल्भो वन्ध्यो वनमाली वनेश्वरः वनस्थो वनगोविन्ध्यो विन्ध्यराजो वनाहव्यः वनेचरो वनाधीशो वनमाला विभूषणः वेणुप्रियो वनाकारो वनाराध्यो वनप्रभुः शम्भु शङ्कर सन्तुष्टः शम्बरारिः शरासनः शबरी प्रणतः शालः शीली मुख ध्वनि प्रियः शकुलः शल्कः शीतः शीतरश्मिः सिताशुकः शीलदः शीकरः शीलः शीलशीली शनश्चरः सिद्ध सिद्धकरः साध्य सिद्धिभुः सिद्धिभावनः सिद्धान्तवल्लभः सिन्धुः सिन्धुतीरनिषेवितः सिन्धुपतिः सरोधीरः सरसीरुहलोचनः सरित्पतिः सरित्संस्थः सरः सिन्धुः सरोवरः सखः सीरपतिः सूतः सचेतः सत्पतिः सितः सिन्धुराजः सदाभूतः सदाशिव सतापतिः सदीशः सदनः सूरिः सेव्यमानः सदीपतिः सूर्यः सूर्यपतिः सेव्यः सेवाप्रिय सनातन सतीशः सर्षीनाथ सतीराजः सतीश्वरः सिद्धिराजः सतीदुष्टः सचिवः सव्यवाहनः सतीनायक सन्तुष्टः सव्यसाची सुमन्तकः सच्चितः सर्वसन्तोषी सर्वारामः सुसिद्धद सर्वाराध्यः सचिवाख्यः सतीपति सुसेवितः सागरः सगरः सार्थः समुद्रः समुद्रप्रियः समुद्रतीरः सन्तुष्टः समुद्रप्रियदर्शनः समुद्रीशः सरोनाथः सरसिज विलोचनः सरसी जलदाकारः सरसी जलदार्चितः समुद्रिकः समुद्रात्मा साध्यमानः सुरेश्वरः
सुरसेव्यः सुरेशानः सुरनाथ सुरार्चितः सुराध्यक्षः सुराराध्यः सुरवन्ध्यविशारदः सुरमुख्यः सुरप्रायः सुरसिन्धुनिवासवान् सुधाप्रियः सुधाधीशः सुधाराध्यः सुधापतिः सुधानाथः सुधाभूतः सुधासागरसेवितः हार्को हीर्को हन्ता कहिस्य रुचिः प्रभुः हव्यवाही हरिद्राभो हरिद्वार समर्दनः हेतुर्हरित्राता हरिनाथो हतुर्हरिप्रियः हरिपूज्यो हरिप्राणे हरिहृष्टो हरीन्द्रकः हरीशो सन्तको हीरो हरिनामपरायणः हरिमुग्धो हरिभ्यो च हरदासो हरीश्वरः हरो हरपतिर्हारो रोहिणी चित्तहारकः हरहितो हरप्राणो हरवाहनशोभनः हासो हासप्रियो हुहुर्हुत्भग हुतवाहनः हुताश्य नो हलिहक्को हलाहल हलायुधः हलाकारो हलीनाशो हलिच्यो च हलिप्रियः हरपुत्रो हरत्साहो हरसूनुर्हरात्मजः हरवन्ध्यो हराधीशो हरान्तको हराकृतिः हरमान्यो हरातस्थो हरवैरी विनाशनः हरशत्रुर्हरा वार्षो अहङ्कारो हरिणीप्रियः हाटकेशो हरेशानो हाटक प्रिय दर्शनः हाटको हाटक परानो हाटक भूषण भूषितः हेतिको हंतको हंसो हंस गतिर हराहव्यः हंसी पतिर हरोन्मतो हंसी शोहर वल्लभः हर युष्प प्रभो हंसी प्रियो हंस विलासकः हर बीज रतो हारी हुरितो हरितापति हरित प्रभुर हरितपालो हरिरन्तरनायकः हरिदिशो हरिप्राणो हरिप्रिय प्रियो हरि हेरम्बो हुंकृति क्रुद्धो हेरम्बानन्दनो हठि हेरम्ब प्राणसहर्ता हेरम्ब हृदयप्रियः क्षमापति क्षणशान्तः शूरधार क्षितीश्वरः क्षितीशः क्षितितः क्षीणः क्षितिपाल क्षितिप्रभुः क्षितीशानः क्षितिप्राणः क्षितिनायक सत्प्रियः क्षितिराजः क्षणाधीशः क्षणपतिः क्षणेश्वरः क्षणप्रियः क्षमानाथः क्षणदा नायकः प्रियः क्षणिकः क्षणदाधीशः क्षणदा प्राणदः क्षत्री क्षमा शोणीपतिः शोभः शोभकारी क्षमाप्रियः क्षमाशीलः क्षमारूपः क्षमामण्डनमण्डितः क्षमानाथ क्षमाधारः क्षमाकारी क्षमाकरः क्षेमः क्षीणरजः शुद्रः शुद्रपान विशारदः क्षुद्रेशानः क्षमाकारः क्षीरपानतत्परः क्षीरशायी क्षणेशान शोणिभृतक्षणदोत्सवः क्षेमकरः क्षमालुब्धः क्षमाशास्त्रविशारदः क्षमीश्वरः क्षमाकामः क्षमाहृदयमण्डनः नीलाद्रि सचराशीषे नीलपर्वतसन्निभः नीलमणिप्रभारम्य शशिभूषणभूषितः शशधरः शरीभूतो मुण्डमालाविभूषितः मुण्डस्थो मुण्डसन्तुष्टो मुण्डमालाधरो नधः दिग्वासा विदिगीकरो दिगम्बर वरप्रदः दिगम्बरीश आनन्दो दिगम्बर तनुद्भवः पिङ्गलैकजटो घ्रष्टो डमरुवादनप्रियः श्रणीकरः श्रणीशानः खड्गधृक् सङ्गपालकः शूलहस्तो मतङ्गाभो मातङ्गोत्सवसुन्दरः अभयङ्कर उधर्वगो लङ्कापति विनाशनः नगाशायो नगेशानो नागमण्डनमण्डितः नगाकोश नगाधीशो नागशायी नगप्रियः घटोत्सवो घटाकारो घण्टावाद्यविशारदः कपालपाणिरम्बेशः कपालासनसाधनः पद्मपाणिकपालश्च त्रिनेत्रो नागवल्लभः किङ्किणीजालसन्तुष्टो जलप्रायो जलाकरः अपमृत्युहरो मायामोहमूलविनाशनः आयुर्धः कमलानाथः कमलाकान्तवल्लभः राज्यदेव राजराजेशी राजीवभट्टशोभनः डाकिनी नायको नित्यो नित्यधर्मपरायणः डाकिनी हृदयज्ञानी डाकिनी देहनाशकः डाकिनी प्राणदः शुद्धः शुद्धय चरितो विभुः हेमप्रभो हिमेशानो हिमानी प्रियदर्शनः हेमदो मर्मदो नामी नामधेयो नमात्मजः वैकुण्ठो वासुकी प्राणो वासुकी कण्ठभूषणः कुण्डलीशो मखध्वंसी मखराजो मर्देश्वरः मखाकारो मखाधीशो मखमाला विभूषणः अम्बिकावल्लभो वाणीर्पतिवर्णी विशारदः
वाणिगहोवाच प्राणश्च वचस्थो वचन प्रियः वेसाधरो दिशामिशो दिङ्गनागो हि दिगीश्वरः दुर्वा प्रियो दुराराध्यो दारिद्र्यभयगञ्जनः तर्क प्रियस्तर्क्यो वितर्कस्तर्कवल्लभः तर्कसिद्धोति सिद्धात्मा सिद्धदेहो गुहास्यः ग्रहगर्भो ग्रहेशानो गन्धगन्धी विशारदः मङ्गलो मङ्गलाकारो मङ्गलवाद्यवादकः मङ्गलीशो विमानस्थो विमानो नैकनायकः बुधेशो विबुधाधीशो बुधवरो बुधाकरः बुधनाथो बुधप्रीतो बुधपन्थ्यो बुधाप्रियः बुधसिंहो बुधपुराणो बुधबुद्धो बुधप्रियः सोम प्रभो मनः सिद्धो मनोज प्राणनाशनः सोमेशो मशकाकारो सोमपः सोमनायकः कामकः कामः बौद्धः कामनाफलदोणियः त्रिदशो दश रात्रेशो दशानन विनाशनः लक्षणो लक्ष्य संभर्ता लक्ष्य संख्यो मनः प्रियः विभाव सूर्णलेशानो नायको नगजा प्रियः नलकान्तिर्मलोत्साहो नरदेवो नराकृतिः नरपतिर्नरेशानो नारायण नरेश्वरः अमिलो मारुतो मासो मासैककरसेवितः मरीचिर्मरेशानो मागधो मगधप्रभुः सुन्दरी सेवकोद्धारी द्वारदेशनिवासनः देविकी गर्भसञ्जातो देविकी सेवकः कुः बृहस्पति कविः शुक्रः शारदा साधकप्रियः शारदा साधकः प्राणः शारदा सेवकोत्सुकः शारदा साधक श्रेष्ठो वीतरागो गज प्रभु मास प्रियो मधु प्राणो मधु मास महोत्सवः मधुपो मधुप श्रेष्ठो मधुपान सदारतिः मोदकादान संप्रीतो मोदका मोदितः आमादो मोदिते नन्दी नन्दकेशो नन्देश्वरः नदी प्रियो नदीनाथो नदीतीररुहस्तपः तपन्स्तापन ताम्रतापः तापकारकः पतंगो गोमुखो गौरो गोपालो गोपवर्धनः गोपतिर्गोपसंहर्ता गोवरन्दैक प्रियोतिगः गर्विष्ठो गुणरम्यश्च गुणसिन्धुर्गुणप्रियः गुणपूज्यो गुणायतो गुणावाद्यो गुणोत्सुकः गुणीशः केवलो गभः सुगर्भो गर्भरक्षकः गांभीर्यधारको धर्ता विधर्ता धर्मपालकः जगदीशो जगन्मित्रो जगत्त्राता जगत्प्रभु जगद्धाता जगद्भोक्ता जगजाप्य विनाशनः जगत्कर्ता जगधर्ता जगजीवनः जीवनः मालती पुष्प सुप्रीतो मालती कुसुम प्रभु मालती कुसुमाकारो मालती कुसुमोत्सवः रसाल मंजरी लुब्धो रसाल निषेवितः रसाल मंजरी रम्यो रसगंध तरुवल्लभः रसाल तरुवासी वै रसाल फल सुंदरः रसाल रस संतुष्टो रसाल रस लालसः केतकी दुष्ट संतुष्टो केतकी गर्भ संभवः केतकी पत्र संकाशः केतकी प्राणनाशनः गर्तस्थो गर्त गंभीरो गर्तेशो गर्तनाथकः गर्त गेशोति गर्तस्थो गर्त शीर निवासकः गणसेव्यो गणाध्यक्षो गणराजो गणाहव्यः आनंद भैरवो भीरु भैरी वेशो सरूर भृंगः सुब्रह्म भैरवो वाम भैरवो भूत भावनः भैरवीतन्यो देवी पुत्रः पर्वत संभवः। महात्म्य नाम्नायेत सहस्रेण स्तुत्वा बटुकभैरवं लभते ह्यत्तुलां लक्ष्मीं देवनामपि दुर्लभम् उपदेशं गुरोर्लब्धा योगे त्रिमङ्गली भवेत् अष्टम्यां वा चतुर्दश्यां वासरे भूमि संभवे शुक्रे वारवी संक्रांतो योगोऽयमुत्तमः प्रभुः तस्मिन् योगे महेशानि सर्वसिद्धिमवाप्नुयात् लक्ष्मावत्तरयन् मन्त्रे मन्त्रराजं नगेश्वरी नित्यकर्म सुसिद्धेऽर्थ तत्फलं लभते ध्रुवम् तेवमेनं पठेन्मत्रो पाठयन् वा यथाविधिः दुर्लभां लभते सिद्धिं सर्वदेव नमस्कृतां न प्रकाश्यं न पुत्रेषु भ्रष्टेषु त कदाचन अन्यथा सिद्धिरोधः स्वाद्वातुलो वा भवेत्प्रियः तव स्यास्य प्रसादेन
देवनायकवत्प्रियः संग्रामे विजयच्छत्रन्मां तनानिव केसरी राजानां वश्येत सद्यो देवानामपि वशं नियतेत् किं वा परं फलं नाथ स्तव राजस्य कथ्यगम् पथ्यन् मनसि सङ्कल्पस्तव येन मुदीरयन् तत् दाप्नोति देवेशं बटुकस्य प्रसादतः आपदा हि विनाशाय कारणं कान्तदुर्लभम् देवासुररणे घोरं देवानामुपकारकम् प्रकाशितं मया नाथ तत्रे भैरवदीपके अपुत्रो लभते पुत्रं षण्मासा निरतो नरः पठित्वा पाठित्वापि स्तव राजमनुत्तमम् दरिद्रो लभते लक्ष्मीभिप्सितामपि निश्चलाम् कन्यार्थी लभते कन्यां सर्वरूपसमन्विताम् प्रदोषे बलिदाने च वश्येदखिलं जगत् वटे वा बिल्वमूले वा रम्भायां विपिनेऽपि वा जपेत सत्मलक्षं मन्त्रराजस्य सिद्धये वर्णलक्षं जपेद्वापि दिङ्गमात्रं हि प्रदर्शित पूज्येनु तिलैर्मावैर्दुग्धैर्मासैर्झषस्तथा घृतपक्वान्नतो वापि जेमनरससङ्कुलः पूज्ये धारेद्वापि स्वमेनं सुसाधकः पठेद्वा पाठेद्वापि यथाविधि सुरप्रिये शत्रुतो न भयेतस्य नाग्निचोरास्त्रवज्रजम् ज्वरादि सम्भववापि सत्यं सत्यं महेश्वर भैरवाराधनाशक्तो यो भवेत् साधकः प्रभो सदाशिवः स विज्ञेयो भैरवेणेति भाणितम् श्रीमद्भैरवराजसेवनविधो व्यग्रभासेदुषः पुंसः पञ्चविद्या भवति नवधा ह्यष्टो तथा सिद्धयः शोणीपालकिरीट कोटिमणसन्मालाभरैर्भूयशो मौढ्यं पादपदपयो जयोर्विज्यते मूर्धनिं प्रभोश्छत्रताम् हर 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 महादेव। ओम श्री बटुक भैरवाय नमः। बटुक भैरव सहस्रनाम स्तोत्र विनियोग अस्य भैरव सहस्रनाम स्तोत्रस्य ब्रह्मानंद भैरव